ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीस्कन्दषट्कम्। षण्मुखं पार्वतीपुत्रं क्रौञ्चशैलविमर्दनं देवसेनापतिं देवं स्कन्दं वन्दे शिवात्मजम्। तारकासुरहन्तारं मयूरासनसंस्थितं शक्तिपाणिं च देवेशं स्कन्दं वन्दे शिवात्मजम्। विश्वेश्वरप्रियं देवं विश्वेश्वरतनूद्भवम् कामुकं कामदं कान्तं स्कन्दं वन्दे शिवात्मजम्। कुमारं मुनिशार्दूल मानसानन्दगोचरं वल्लीकान्तं जगद्योनिं स्कन्दं वन्दे शिवात्मजम्। प्रलयस्थितिकर्तारम् आदिकर्तारमीश्वरम् भक्तिप्रियं मदोन्मत्तं स्कन्दं वन्दे शिवात्मजम्। विशाखं सर्वभूतानां स्वामिनं कृत्तिकासुतं सदा बलं जटाधारं स्कन्दं वन्दे शिवात्मजम्। स्कन्दषट्कं स्तोत्रमिदं यः पठेत् शृणुयान्नरः वाञ्छितान् लभते सद्यः शान्ते स्कन्दपुरं व्रजेत्।